ಎಲ್ಲರೂ ವೀರ ನಮ್ಮ ಮನೆ ಗುರುಗಳನ್ನು ಮನಸ್ಸಿನಲ್ಲಿ ಸ್ಮರಣೆ ಮಾಡಿಕೊಂಡು ಬಹಳ ಭಕ್ತಿಯಿಂದ ಸನ್ನಿಧಿಯಲ್ಲಿ ಪ್ರಾರ್ಥನೆಯನ್ನು ಮಾಡೋದು ನಾನದಾಯಕ ಗುರುವೇ ಸದಾಚಾರ ಗುರುವೇ कष्टर गुर्े शाद गुर् मुक्तिदायक गुर्व दर्शन गुर्वे शरणाति ॐ नमः शिवाय साय हरहे परमात्मने, परमात्मने। प्रणतः ीरलिङ्गेशाय नमो नमः दीननानु समस्तलोककेदानिनी नो विचारिसलु तिहीननानु महामहिमा कैवल्यपतिनी नो सो नम्मनु अनवरता देवा रक्षिसो नम्मनु अनवरता

नमः चैतन्यं शातं शन्तं व्योमातीतं निरञ्जनं

शांति, शांति, शांति वीरेंद्र केशव तारकानंदप्री महास्वामी जी की गुरु वीरलिंगेश्वर महाराज की रेबण सिद्धेश्वर महाराज की सकल साधु संत महाराज की शिवा शिव मैलोटोटे को